श्रीगणेशाय नमः। अथ श्रीशनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्रीशनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप्छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप्छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानं नीलाम्बरो नीलवपुः किरीटी ग्रद्रष्टि तत्रास्तकरोदनुस्मान् चतुर्भुजा सूर्यसुता प्रसन्ना सदा मम स्याद्वरदा प्रशान्तः। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेर्यदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना। यत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेर्यदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं बृहस्पतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना। यत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयके कवचं पठते नित्यं न पीडा जायते क्वचित्।
इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्यदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्यदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्यदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं
शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्मनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्मनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता
कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पिलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्हृदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पिलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येण पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्हृदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षा पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पिलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः
व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्यदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौर्येर्यदिमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमुजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्येर्यन्निर्मितं पुरा द्वादशाष्टम जन्मस्थ दोषान् नाशयते सदा जन्मलग्नस्थितान् दोषान्
सर्वान्नाशयते प्रभु। शृणुष्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेर्हृदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं। शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दना। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजा। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातु सितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमुजानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तु मृत्युस्थानगतोऽपि वा। कलत्रस्तु गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्येर्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान् नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभु। श्री शनिवज्रपञ्जरकवचं सम्पूर्णम्।